अथ देवी अपराध स्त्रोत्र न मंत्र नो यंत्र तदपी च न जाने सुतिमहो न चावानं ध्यानं तदपी च न जाने स्तुति कथा न जाने तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं क्लेशहरणं विधेरज्ञान्रविण विलहेणा लसतया विधेयासज्ञात्वा तव चरणयो च्युतिरभूत् तदेतच्छात्रव्यं जननि सकलोदरण्य शिवे कुपुत्रो जयेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननी भवः शन्ति सरला परान्ते सामन्ते विरलतरलोहं तव सुत मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो कश्चिदपि गुमाता न भवति जगन्मातस्मातस्तव चरणसेवा न रचिता न मात देवी द्रविणमपि भूयस्तव मया तथापि त्वां मयिनिरुपमं यत् कुरुषि कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परीत्यत्वा देव विविधविधसेवा कुलतया मया पञ्चासीत् रमपनीते तु वयसि इदानीं चेत् मास्तवधिकृपानापि भविता निरालम्बोलम्बो दरजननिकं यामि शरणं सपाको जल्पाको भवति मधुपाकोपम गिरा निरातङ्को विहरति चिरं कोटि तवाणे तवापाणि कर्णे विशति मनुवाणि फलमिद जनाः को जपविरो चिताः स्मालेवो गरलमसनान्द्विपटधरो जटाधारी कण्ठे हारी पशुपति कपाली भूते सो भजति जगदी सकदवी भवानी त्वं प्राणी ग्रहण परिपाटी फलमिदं न नम। मोक्षस्य आकांक्षा भव विभव वांछापि नवीयानां पेषमुखीषु चेच्छापि न पुनः अतस्त्वं संयाः चे जननि जननं यातु मम वे नृडानी रुद्राणि शिव शिव भवानीति शपद ाराधितासि विधिना विविधोपचारे किं रुष्यचिन्तनपरेण कृतं वचोभि श्यामे त्वमे यदि किञ्चनमयि यनाथे दस्ते कृपामुचितं मम परमं त्वमेव आपात्सु स्मरणं त्वदीयं करोमि दुर्गे करुणा वैसि न थित्वं मम भावयेथा सुदातृसाता जननी स्मरन्ति जगदं बविचेतमन्त्र चेत्महि अपराध परं परा परं न हि माता समुपेत्सति सुतं मत्समः पाप नास्ति पापाग् त्वं समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु इति श्री श्रीशंकाचार्य अपराध दिव्यपराध स्त्रोत्रपूर्ण